ओर्यां विषण उरुगायैकते सोमस्तपो रक्षस्व मात्वादभन्न कदाचनस्तरीरसीनेन्द्रश्चसीदाशुभे उपोपेन्नो मघवन् भूय इन्नुते दानन्देवस्य पृच्छत आदित्येभ्यस्त्वा कदाचन प्रविच्छस्युभे निपासि जन्मनि तुरीयादित्यसवनन्त इन्द्रियस्थावमृतं दिव्यादित्येभ्यस्त्वा यज्ञो देवानां प्रत्येति सुम्नमादित्यासो भवतां हृदयन्तः आवोर्वाची सुमतिर्वृत्या दग्गुंहोश्चिद्या परिवो वित्तरा सदादित्येभ्यस्त्वा विवस्वन्नादित्यैकते सोमपीठस्तस्मिन् मत्स्वस्मै नरोपचसे ददात न जदा शीर्दा दम्पतिवामश्नुतः पुमान् पुत्रो जायते विन्दते स्वधा विश्वाः रप एधते गृहे वामद्य सवितर्वाममुष्व दिवे दिवे वामस्मभ्यगुंसावीः वामस्य इक्षयस्य देवभूरे रयाधिया वामभाजास्याम उपयाम गृहीतोऽसि सावित्रोऽसि च नो धाश्च नो धा असि च नो मयि देहि जिन्वजज्ञपतिं भगाय देवाय त्वा सवित्रे उपयाम गृहीतोऽसि सुशर्मासि सुप्रतिष्ठानो बृहदुक्षाय नमः विश्वेभ्यस्त्वा देवेभ्य एकते यो निर्विश्वेभ्यस्त्वा देवेभ्यः उपयाम गृहीतोऽसि बृहस्पतिसुतस्य देवसोमत इन्दोरिन्द्रियावतः पत्नीवतो ग्रहां वृद्ध्यासम् अहं परस्तादहमवस्ताद्यदन्तरिक्षं तदु मे पिता भूत अहं सूर्यमुभयतो ददर्शाहं देवान् परमं गुहाजत अग्नाइ पत्नीवंसजुर्देवे नत्वष्ट्रा सोमं पिब स्वाहा प्रजापतिर्वृखासिरेतो धारेतो मोहितेः प्रजापतिस्ते विष्णोरेतो धसोरेतो धामशीय उपयाम गृहीतोऽसि हरिरसि हार्य जनो हर्भ्यन्त्वा अर्जोत्थानास्थसह सोमा इन्द्राय जस्ते अश्वसनिर्भक्षो जोगो सनिस्तस्य त इष्टयजुहस्तुतस्तो तस्य शस्थोक्थस्योपहूतस्योपहूतो भक्षयामि देवकृतस्यैनसो वयजनमसि मनुष्यकृतस्यैनसो वयजनमसि पितृकृतस्यैनसो वयजनमस्यात्मकृतस्यैनसो वयजनमस्यैनस एनसो वयजनमसि जच्चाहमेनो विद्वांश्चकार जच्चा विद्वांस्तस्य सर्वस्यैनसो वयजनमसि संवत्ससा पयसा सन्तन् वीरगन्महि मनसा सगुंशिवेन दष्टासु तत्रोऽभिदधातुराय नुमस्तु तन्वो यद्विलिष्टं समिन्द्रणो मनसा नेखिगोभिः सगुंसूरिभिर्मघवन् सपुष्पस्य सम्ब्रह्मणा देवकृतञ्जगस्ति सन् देवानागुसुमतौ जज्ञीया नागुस्वाहा संवर्चसा पयसा सन्तनूभिरगन्महि मनसा सगुंशिवेन त्वष्टासु तत्रोऽभिदधातुराय नुमाष्टु तन्वो यद्विष्टं। धातारातिः सवितेदञ्जुखन्तं प्रजापतिर्निधिपादेवो अग्निः त्वष्टाविष्णुः प्रजया सग्गुरराणाजमानाय द्रविणं दधातु स्वाहा। सुगावो देवाः सदना अकर्मज आजग्मे दद्भूसवनञ्जुखाणाः परमाणावहमान कविकुख्यस्मे दत्तवसवोऽवसूनि स्वाहा। जां आवह उषतो देवदेवांस्तान् प्रेरयस्वे अग्ने सौधस्थे जक्षिवाग्मुसाः पपिवाग्मुसश्च विश्वे सङ्गर्मकुस्वरातिष्ठतानुस्वाहा। फयग्मुहित्वा प्रयतिजज्ञे अस्मिन्नग्ने होता रमव्रेणीमहीह रेधभया रेधभूताशमिष्ठाः प्रजानन्यज्ञमुपया विद्वान् स्वाहा। देवा गातुमिदो गातुं विद्वा गातुमित मनस्वत इमं देवजज्ञ स्वाहा। पातेधाः यज्ञं गच्छ यज्ञं गच्छ यज्ञपतिं गच्छ स्वाञ्जोनिं गच्छ स्वाहा। एकते यज्ञो यज्ञपते सह सूक्तरातः सर्ववीरस्तञ्जुस्व स्वाहा। माहि चूर्मा प्रेदाकु उर्गुहिराजा वरुणश्च कारसूर्य पन्थामन्वेतवा अपदे पादा प्रतिधातवे वरुतापवक्ता हृदया विदश्चित नमो वरुणाय विष्टितो वरुणस्य पाशाः अग्नेरनीकमप आविवेशापान्नपात्प्रतिरक्षन् न सुजं दमे दमे समिधञ्जक्ष्यग्ने प्रतीते जिह्वाघृतमुच्चरण्यस्वाहा। समुद्रे ते हृदयमुपसन्ताः सन्त्वाविशन्वोखधीरुतापाः यज्ञस्य त्वा यज्ञपते सूक्तोक्तौ नमो वाके विधेमोजस्वाहा। देवीराप एकभो गर्भस्तग्गु सुप्रीतग्गु सुभ्रेतं बिभ्रेत देव सोमैकते लोकस्तस्मिन् च वक्ष्व हरि च वक्ष्व अवभृथनिचुं पुननिचेरुरसि निचुं पुनः अवदेवैर्देवकृतमेन यासिखमवमर्त्यैर्मर्त्यकेतं पुरुरावण देवरिखस्पाहि देवानापुंसमिदसि ये चतुर्दशमास्यो गर्भो जरायुणा सह यथायं वायुरेजति यथा समुद्र एजति एवायं दशमास्यो अस्रजरायुणा सह यस्यैते जज्ञियो गर्भो यस्यैजो निरहिरण्ययि अङ्गान्यहृता यस्य तं मात्रा समजीगमकुस्वाहा। पुरुदस्मो विकुरूप इन्दुरन्तर्महिमानमानञ्जधीरः एकपदीं द्विपदीं त्रिपदीं चतुष्पदीं अष्टापदीं भुवना प्रथन्ताकुस्वाहा। मरुतो यस्य इक्षये पाथ दिवो विमहसः ससुगोपातमो जनाः महिद्यौः पृथिवी च न इमं यज्ञं मिमिक्षतां बिभ्रेतान्नो भरीमभिः आतिष्ठवृत्रहन् युक्ता ते ब्रह्मणा हरि अर्वाचीनगुंसुते मनोग्रावा प्रेणोद्वग्नुना उपयाम गृहीतोऽसीन्द्राय त्वा खोडशिन एकतेजो निरिन्द्राय त्वा खोडशिने जुक्ष्वाहिकेशिना हरिव्रेखणा कक्षप्रा अथान इन्द्र सोमपागिरामुपश्रुतिञ्चर। उपयाम गृहीतोऽसीन्द्राय त्वा खोडशिन एक तेजो निरिन्द्राय त्वा खोडशिने इन्द्रमित्थरिपहतो प्रतिदृष्टशवसम्म रेखीणां च स्तुतिरूपजज्ञं च मानुखाणम् उपयाम गृहीतोऽसीन्द्राय त्वा खोडशिन एक तेजो निरिन्द्राय त्वा खोडशिने तस्मान्न जातः परो अन्यो अस्ति च आविवेश भुवनानि विश्वा प्रजापतिः प्रजया सद्गुरराण ज्योतिर्गुखि स च ते स खोडशि इन्द्रश्च सम्राड्वरुणश्च राजातौ ते भक्षं च क्रतुरग्र एतं तयोरहमनुभक्षं भक्षय विवाग्देवी जुखाणा सोमस्य तृप्यतु सह प्राणेन स्वाहा अग्ने पवस्वस्वपा अस्मे वर्चाः सुवीर्यं दधद्रयिं मयि पोखम् उपयाम गृहीतोऽस्यग्नये त्वा वर्चस एकते जो उपयाम गृहीतोऽस्यग्नये त्वा वर्चस एक तेजो निरग्नये त्वा वर्चसे अग्ने वर्चस्विन् वर्चस्वांस्त्वं देवेक्वसि वर्चस्वा नहं मनुष्ये कुभूयासम् उत्तिष्ठन्नोजसा सह पीत्वी क्षिप्रे अवेपयाः सोममिन्द्रचमूसुतम् उपयाम गृहीतोऽसीन्द्राय त्वौजस एकते जो निरिन्द्राय त्वौजसे इन्द्रौ जिष्ठौ जिष्ठस्त्वं देवेक्वस्योजिष्ठोऽहं मनुष्ये कुभूयासम् अदृश्यमस्य केतवोऽपि जना अनुभ्राजन्तो अग्नयोजथा उपयाम गृहीतोऽसि सूर्याय त्वा भ्राजायैखते योनिः सूर्याय त्वा भ्राजाय सूर्यभ्राजिष्ठभ्राजिष्ठस्त्वं देवेक्वसि भ्राजिष्ठोऽहं मनुष्ये कुभूयासम् उद्यञ्जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् उपयाम गृहीतोऽसि सूर्याय त्वा भ्राजायैकतेजोनिः सूर्याय त्वा भ्राजाय आजिघ्रकलशं मिषत्वा विशन्विन्दवः पुनरुर्जातस्वानः सहस्रं धुक्ष्वरुधा प्रापयस्वती पुनर्मा विशतद्रयिः ईडेरन्ते हव्ये काम्ये चन्द्रे ज्योते दिति सरस्वती मोहि विश्रुति एता ते अग्ने नामानि देवेभ्यो मा सुकृतं ब्रूतात् फिन इन्द्रमृधो जहिनी च प्रेतन्यतः जो अस्मां अभिदासत्यधरङ्गमया तमः उपयाम गृहीतोऽसीन्द्राय त्वा विमृध एकते जो निरिन्द्राय त्वा विमृधे वाचस्पतिं विश्वकर्माणमूतये मनोजुवं वाजे अद्याहुवेम स नो विश्वानि हवनानि जोखद्विश्वशम्भुरवसे साधुकर्मा उपयाम गृहीतोऽसीन्द्राय त्वा विश्वकर्मण एकते जो निरिन्द्राय त्वा विश्वकर्मणे विश्वकर्मण्हविखावर्धनेन त्राता रवीन्द्रमकृणोरवध्यं तस्मै विशाः समनमन्तपूर्विलयमुग्रोऽपि हव्योजथा सत उपयाम गृहीतोऽसीन्द्राय त्वा विश्वकर्मण एकते जो निरिन्द्राय त्वा विश्वकर्मणे उपयाम गृहीतोऽस्यग्नये त्वा गायत्रच्छन्दसं गृह्णामीन्द्राय त्वा त्रिष्टुप्छन्दसं गृह्णामि विश्वेभ्यस्त्वा देवेभ्यो। जगच्छन्दसं गृह्णाम्यनुष्टुप्ते उपयाम गृहीतोऽस्यग्नये त्वा गायत्रच्छन्दसं गृह्णामीन्द्राय त्वा त्रिष्टुप्छन्दसं गृह्णामि विश्वेभ्यस्त्वा देवेभ्यो जगच्छन्दसं गृह्णाम्यनुष्टुप्तेऽभिगराः प्रेषीणां त्वा पद्मन्ना धूनोमि कुकूननानां त्वा पद्मन्ना धूनोमि भन्दनानां त्वा पद्मन्ना धूनोमि मदिन्तमानां त्वा पद्मन्ना धूनोमि मधुन्तमानां त्वा पद्मन्ना धूनोमि शुक्रं त्वा शुक्र आधूनोम्यह्नो रूपे सूर्यस्य रश्मिकु ककुभग्रूपं रेखवस्य रोचते बृहच्छुक्राः शुक्रस्य पुरोगाः सोमः सोमस्य पुरोगाः यत्ते सोमादाभ्यन्नामज तस्मै त्वा गृह्णामि तस्मै ते सोम सोम यस्वाहा उषित्वं देव सोमाग्नेः प्रियं पातु पीहि पशित्वं देव सोमेन्द्रस्य प्रियं पातु पीष्यस्मत्सखा त्वं देव सोमविश्वेकं देवानां प्रियं पातु पीहि इहरतिरिहरमुत्वमिह थ्रेतिरिह स्वाहा उपसृजन् धरुणं मात्रे धरुणो मातरन्धयन्न रायस्पोखमस्मासु दीधरत् स्वाहा सत्रस्य रथीयस्य गन्मज्योतिरमृता अभूम दिवं पृथिव्या अध्यारुहाम विरामदेवं ज्योतिः जुवन्तमिन्द्रा पर्वता पुरो युधाजो नः प्रेतन्यादपतन्तमित्थतं वज्रेण तन्तमित्थतम् जुवन्तमिन्द्रा पर्वता पुरो युधाजो नः प्रेतन्यादपतन्तमित्थतं वज्रेण तन्तमित्थतम् दूरे चत्तायच्छन् सद्गहनं यदि नक्षत अस्माकं शत्रून् परिशूरविश्वतो धर्माद अस्माकं शत्रून् परिशूरविश्वतो धर्मादरेखीष्टविश्वतः भूर्भुवः स्वाहा सुप्रजाः प्रजाभिः स्याम सुवीरावीरैः सुपोखाः पोखैः परमेष्ठ्यभिधीतः प्रजापतिर्वाजव्याहृतायामन्धो अच्छेतः सविता संज्ञां विश्वकर्मा दीक्षायां पूखा सोमक्रयण्यामिन्द्रश्च मरुतश्चक्रयाय पोत्थितोऽसुरः पण्यमानो मित्रः क्रीतो विष्णुः शिपिविष्ट ऊरावासन्नो विष्णुर्नरन्धिकः प्रोह्यमाणः सोम आगतो वरुण आसन्ध्य मासन्नोऽग्निराग्निध्र इन्द्रो हविर्धाने थर्वोपावह्रियमाणो विश्वे देवा अग् शुकुन्युक्तो विष्णुराप्रीतपा आप्याजमानो जमाहासूयमाणो विष्णुः संभ्रियमाणो वायुः पूयमानः शुक्रः पूतः शुक्रः क्षीरश्रीर्मन्थि सप्तश्रीर्विश्वे विश्वे देवाश्चमसे खून्नीतोऽसुरेः मायोद्यतोर्द्रोहूयमानोपातोभ्य वृत्तो नृचक्षाः प्रतिख्यातो भक्ष्यो भक्ष्यमाणः पितरो नार शग्गुंसाः सन्नः सिन्धुरवभृतायोद्यतः समुद्रोभ्य। व्रीयमाणाः सलिलाः प्रप्लुतो जयोरोजसास्कभिता रजागुर्वीर्जे विर्वीरतमाशविष्ठा जापत्येते अप्रतीता सहो विर्विष्णु अगन्वरुणा पूर्वभूतौ देवान् दिवमगन् यज्ञस्ततो माद्रवीणमष्टुमनुख्यानन्तरिक्षमगन् यज्ञस्ततो माद्रवीणमष्टुपित्रेन्द्रथिवीमगन् यज्ञस्ततो माद्रवीणमष्टुजङ्कञ्च लोकमगन् यज्ञस्ततो मे भद्रमभूत चतुस्त्रिंशत्तन्तवो जेवितत्निरे च इमं यज्ञकुस्वधया ददन्ते ते खाञ्छिन्नग्गुंसमवेतद्दधा विश्वागमो अप्येतु देवान् यज्ञस्य दोहोऽपि ततः पुत्रासो अष्टधा दिवमन्वाततान् सजज्ञदुक्षमहि मे प्रजा याकुरायस्पोखं विश्वमायुरशीय स्वाहा आपवस्व हिरण्यवदश्ववत्सोमवीरवद वाजङ्गो मन्तमाभर स्वाहा। हरिः ॐ। देवसवितः प्रसुवजज्ञं प्रसुवजज्ञपतिं भगाय दिव्यो गन्धर्वः केतपुः केतन्नः पुनातु वाचस्पतिर्वा जन्नः स्वदतु स्वाहा। ध्रुवसदन्त्वान् रेखदं मनः सदमुपयामगृहीतोऽसीन्द्राय त्वा जुष्टं गृह्णाम्येकतेजो निरिन्द्राय त्वा जुष्टतमं अप्सुखदन्त्वा घृतसदं मसदमुपयामगृहीतोऽसीन्द्राय त्वा जुष्टं गृह्णाम्येकतेजो निरिन्द्राय त्वा जुष्टतमं पृथिवी सदन्त्वान्तरिक्षसदं दिवि सदं देवसदन्नाकसदमुपयामगृहीतोऽसीन्द्राय त्वा जुष्टं गृह्णाम्येकतेजो निरिन्द्राय त्वा जुष्टतमं ग्रहा ऊर्जाहुतयोऽप्यन्तो विप्रायमतिं तेखां विषप्रियाणां फोहमिखमूर्जग्मो समग्रभमुपयामगृहीतोऽसीन्द्राय त्वा जुष्टं गृह्णाम्येकतेजो निरिन्द्राय त्वा जुष्टतमं सम्प्रेचौस्थः सम्माभद्रेण प्रेङ्क्तं विप्रेचौस्थोऽभीमा पाप्मना प्रेङ्क्तम् इन्द्रस्य वज्रोऽसिवाजसास्त्वयायं वाजपुंसेत वाजस्यानुप्रसवे मातरं महिमदितिन्न वचसा करामहे यस्यामिदं विश्वं भुवनमा विवेश तस्यान्नो देवाः सविता धर्मसा विखत अप्स्वन्तरमृतमप्सुभेखजमपामुतप्रशस्तिह्वश्वावतवाजिनः देवीरापो व ऊर्मिः प्रतूर्तिः ककुन्मान्वाजसास्तेनायं वाजगुंसेत वातो वामनो वा गन्धर्वाः सप्तविंशतिः ते अग्रेष्वमयुञ्जंस्ते अस्मिन् जवमादधुः वातर्गुहा भवप्पा जिन्युज्यमान इन्द्रस्येव दक्षिणाः श्रियैति जुञ्जन्तु त्वामरुतो विश्ववेदस आतेत्पष्टापत्सु जवन्दधातु जवोजस्ते वाजिन्निहितो गुहा जाहास्येने परितो अचर्चपाते तेन नो वाजिन् बलवान् बलेन यजिच्च भव समने च पारयिष्णुः वाजिनो वाजजितो वाजगु सहस्रेवाकुंसो बृहस्पतिर्वा गमवजिह्रत। देवस्याग्ं सवितुः सवे सत्यसवसो बृहस्पतिर्तमन्ना कगुरुहेयम् देवस्याग्ं सवितुः सवे सत्यसवस इन्द्रस्योत्तमन्ना कगुरुहेयम् देवस्याग्ं सवितुः सवे सत्यप्रसवसो बृहस्पतिर्तमन्ना कमरुहम् देवस्याग्ं सवितुः सवे सत्यप्रसवस इन्द्रस्योत्तमन्ना कमरुहम् बृहस्पते वाजञ्जय बृहस्पतये वाच वदत बृहस्पतिं वाजन् बृहस्पते वाजञ्जय बृहस्पतये वाचं वदत बृहस्पतिं वदत बृहस्पतिं वाजञ्जापयत इन्द्रवाजञ्जयेन्द्राय वाचं वदतेन्द्रं वाजञ्जापयत एखावहा सा सत्या संवागभूद्येन्द्रं वजमोजीजपता एखावहा सा सत्या संवागभूद्येन्द्रं जया बृहस्पतिं वाजमजीजपताजि जपत बृहस्पतिं तिं वाजं वनस्पतयो विमुच्यध्वम् एखावहा सा सत्या संवभूद्येन्द्रं वजमजीजपताजीजपतेन्द्रं वजं वनस्पतयो विमुच्यध्वम् देवस्याग्ं सवितुः सवे सत्यप्रसवसो बृहस्पतिर्वाजजितो वाजञ्जेकम् वाजिनो वाजजितोध्वनुस्कभ्नुवन्तो जो जनामिमानाः काष्ठां गच्छत एकस्य वाजिक्षिपणिन्तुरण्यतिग्रीवायां बद्धो अपि कक्ष आसनि क्रतुन्दधिक्रा अनुसग्गुं सनिख्योदत्पथामङ्काकुस्यन्वा पनिफणत्स्वाहा उतस्माच्छद्रवतस्तुरण्यतः पर्णन्नवे प्रवर्थिनः शेनस्येव ध्रजतो अङ्कसम्परिदधिक्रामणः सहोच्चातरित्रतः स्वाहा षण्णो भवन्तु वाजिनो हवे हृदेवतात मितद्रवः स्वर्गाः जम्भयन्तो हिं व्रेकगो रक्षागुसि सनेम्यस्मद्यूयवन्नमीवाः तेनो अर्वन्तो हवनश्रुतो हवं विश्वे शृण्वन्तु तुवाजिनगु स्वाहा वाजिनो मितद्रवाः। पुनः एक बार ध्यान देके बोलो, गलती मत करो। कौन सा मंत्र है? उतस्मास्य ना। जम्भयन्तो हिं व्रेकगो रक्षागुसि सनेम्यस्मद्यूयवन्नमीवाः तेनो अर्वन्तो हवनश्रुतो हवं विश्वे शृण्वन्तु वाजिनो मितद्रवाः सहस्रसा मेधसाता सङ्ख्यवो महोजे धनपुंसमिथे कुजभ्रिरे वाजे वाजे वतवाजिनो नो धने कुव्यप्रा अमृता रेतज्ञाः अस्य मध्वाः पिबतमादयध्वं तृप्ताजा तपथिभिर्देवयानैः आमावाजस्य प्रसवो जगम्यदेमेद्यावा पृथिवी विश्वरूपे आमागन्तां पितरा मातरा चामा सोमो अमृतत्वेन गम्यात। वाजिनो वाजजितो वाजगु सहस्रेवागुंसो बृहस्पतिर्भगमवज्घ्रतनिम्रजानाः आपये स्वाहा स्वापये स्वाहा बीजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा हर्पतये स्वाहान्ये मुक्ताय स्वाहा मुक्ताय वैनकुंशिनाय स्वाहा वीनकुंशिन अन्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा आयुर्जज्ञेन कल्पतां प्राणो जज्ञेन कल्पतां चक्षुर्जज्ञेन कल्पतां श्रोत्रं जज्ञेन कल्पतां पृष्ठं जज्ञेन कल्पतां जज्ञो जज्ञेन कल्पतां प्रजापतेः प्रजा अभूमस्वर्देवा अवन्मामृता अभूम अस्मे वो अस्त्विन्द्रियमस्मे वर्चागुसि सन्तु वाः। नमो मात्रे पृथिव्यै नमो मात्रे पृथिव्या इयन्ते राड्यन्त सिजमनो ध्रुवोऽसि धरुणः कृख्ययित्वा क्षेमायित्वा रज्जयित्वा पोखायित्वा वाजस्येमं प्रसवाः सुखुवेग्रे सोमगुराजा नमो खधिक्वप्सु ता अस्मभ्यं मधुमतिर्भवन्तु भयगुं राष्ट्रे जागृयाम पुरोहिताः स्वाहा। वाजस्ये मां प्रसवाः शिश्रिये दिवमिमा च विश्वा भुव वाजस्ये मां प्रसवाः शिश्रिये दिवमिमा च विश्वा भुवनानि सम्राट ओदित्सन्तन्दापयत् प्रजा नञ्चनोरयिगुं सर्ववीरन्नियच्छतु स्वाहा। वाजस्य प्रसव आबभूवे मा च विश्वा भुवनानि सर्वतः सनेमि राजा परियाति विद्वान् प्रजां वाजस्य प्रसव आबभूवे मा च विश्वा भुवनानि सर्वतः सनेमि राजा परियाति विद्वान् प्रजां पुष्टिं वर्धयमानो अस्मे स्वाहा। सोमगुं राजानमवसेऽग्निमन्वा रभामहे आदित्यान् विष्णुं सूर्यं ब्रह्माणं च बृहस्पतिं स्वाहा। अर्जमणं बृहस्पतिमिन्द्रं दानाय चोदय वाचं विष्णुं सरस्वतीं सविता रञ्च वाजिनं स्वाहा। अग्ने अच्छावदेहन अग्ने अच्छावदेहनः प्रतिनः सुमना भव प्रणो चक्षसहस्रजित्वगुहि धनुदा असि स्वाहा। प्रणो चक्षत्वर्जमा प्रपूषा प्रबृहस्पतिः प्रवाग्देवी ददातु नः स्वाहा। देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूषणो हस्ताभ्यां सरस्वत्यै वाचो जन्तुर्जन्त्रिये दधामि बृहस्पतिष्ट्वा साम्राज्येन विहिञ्चाम्यसौ। अग्निरेकाक्षरेण प्राणमुदजयत्तमुच्चे खमश्विनौ द्व्यक्षरेण द्विपदो मनुख्यानुदजयतान्तानुच्चेखं विष्णुस्त्र्यक्षरेण त्रिलोकानुदजयतानुच्चेखगु सोमश्चतुरक्षरेण चतुःपदाः पशूनुदजयतानुच्चेखं पूषा पञ्चाक्षरेण पञ्चदिशानुदजयत्। दिश उदजयता उच्चे खग्गु सविता खडक्षरेण खडृतूनुदजयतानुच्चे खं मरुताः सप्ताक्षरेण सप्तग्राम्यान् पशु नुदजयंस्तानुच्चे खं बृहस्पतिरष्टाक्षरेण गायत्रीमुदजयतामुच्चे खं मित्रो नवाक्षरे त्रिव्रेतगुस्तोममुदजयतमुच्चे खं वरुणो दशाक्षरेण विराजमुदजयतामुच्चे खमिन्द्र एकादशाक्षरे त्रिष्टुभमुदजयतामुच्चे खं विश्वे देवा द्वादशाक्षरे न जगतिमुदजयंस्तामुच्चे खं वसवस्त्रयो दशाक्षरेण त्रयोदशगुस्तो ममुदजयंस्तामुच्चे खग्गो रुद्राश्चतुर्दशाक्षरे न चतुर्दशगुस्तो ममुदजयंस्तामुच्चे खमादित्याः पञ्चदशाक्षरेण पञ्चदशगुस्तो ममुदजयंस्तामुच्चे खमदितिः षोडशाक्षरेण षोडशगुस्तो ममुदजयतमुच्चे खं प्रजापतिः सप्तदशाक्षरेण सप्तदशगुस्तो ममुदजयतमुच्चे खं एखते निर्ऋते भागस्थञ्जुखस्वाहाग्निनेत्रेभ्यो देवेभ्यः पुरः सद्भ्यः स्वाहा जमनेत्रेभ्यो देवेभ्यो दक्षिण सद्भ्यः स्वाहा विश्वदेवनेत्रेभ्यो देवेभ्यः पश्चात् सद्भ्यः स्वाहा मित्रावरुणनेत्रेभ्यो वा मरुन्नेत्रेभ्यो वा देवेभ्य उत्तरा सद्भ्यः स्वाहा सोमनेत्रेभ्यो देवेभ्य उपरि सदो दुवस्वद्भ्यः स्वाहा उपरिसद्भ्यो दुवस्वद्भ्यः स्वाहा उपरिसद्भ्यो दुवस्वद्भ्यः स्वाहा जे देवा अग्निनेत्राः पुरः सदस्तेभ्यः स्वाहा जे देवा जमनेत्रा दक्षिणा सदस्तेभ्यः स्वाहा जे देवा विश्वदेवनेत्राः पश्चात् सदस्तेभ्यः स्वाहा जे देवा मित्रावरुणनेत्रा वा मरुन्नेत्रावोत्तरा सदस्तेभ्यः स्वाहा जे देवाः सोमनेत्रा उपरि सदो दुवस्वन्तस्तेभ्यः स्वाहा अग्ने सहस्व प्रेतना अभिमातिरपास्य दुष्टरस्तरन्नरातिर्वर्चोध यज्ञवाहसि देवस्य त्वा सवितुः प्रसवेश्विनोर्पा उभ्यां पूषणो हस्ताभ्याम् उपागुषोर्वीर्चेण जुहोमिहतग्गो रक्षाः स्वाहा रक्षसान्त्वापधाय वदिक्ष्म रक्षो वदिक्ष्मामुमसौहताः सविता त्वा समानागुसुवता मग्निर्बृहपतीनागुसोमोपवनस्पतीनां बृहस्पतिर्वाच इन्द्रो ज्येष्ठाय रुद्राः पशुभ्यो मित्राः सत्योपवरुणो धर्मपतीनां इमं देवा असपत्नगु सुवध्वं महते क्षत्राय महते ज्येष्ठाय महते जानराज्याय इन्द्रस्येन्द्रियाय इममुख्यपुत्रमुख्यै पुत्रमस्यै विष एकभूमि राजा सोमोऽस्माकं ब्राह्मण नागुराजा हरिः ॐ अपो देवा मधुमतिरगृह्णन्नूर्जस्वति राजस्वश्चितानाः जाभिर्मित्रावरुणा वभ्यखिञ्चन्याभिरिन्द्रमनयन्त्यरातिः। वृषण ऊर्मिरसि राष्ट्रं मे देहि स्वाहा। वृषण ऊर्मिरसि राष्ट्रमुखमयि देहि प्रेघोषेण श्रीराष्ट्रदा राष्ट्रं मे देहि स्वाहा। प्रेघोषेण श्रीराष्ट्रदा राष्ट्रमुखमयि देह्यर्थे तस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहार्थे तस्थ राष्ट्रदा राष्ट्रमुखमयि दत्तौ च स्वतिस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा च स्वतिस्थ राष्ट्रदा राष्ट्रमुखमयि दत्तापाः परिवाहिणीस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहापाः परिवाहिणीस्थ राष्ट्रदा राष्ट्रमुखमयि दत्तापां पतिरसि राष्ट्रदा राष्ट्रं मे देहि स्वाहा पां पतिरसि राष्ट्रदा राष्ट्रमुखमयि देश्यपाङ्गर्भोऽसि राष्ट्रदा राष्ट्रं मे देहि स्वाहा पाङ्गर्भोऽसि राष्ट्रदा राष्ट्रमुखमयि देहि सूर्जत्वचस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा सूर्जत्वचस्थ राष्ट्रदा राष्ट्रमुखमयि देहि सूर्जवर्चस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा सूर्जवर्चस्थ राष्ट्रदा राष्ट्रमुखमयि दत्तमान्दास्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा मान्दास्थ राष्ट्रदा राष्ट्रमुखमयि दत्त प्रजक्षितस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा प्रजक्षितस्थ राष्ट्रदा राष्ट्रमुखमयि दत्त पाशास्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा पाशास्थ राष्ट्रदा राष्ट्रमुखमयि दत्त शविष्ठास्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा शविष्ठास्थ राष्ट्रदा राष्ट्रमुखमयि देहि देश्यपाङ्गर्भोऽसि राष्ट्रदा राष्ट्रं दत्त शक्वरीस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा शक्वरीस्थ राष्ट्रदा राष्ट्रमुखमयि दत्त जनभ्रेतस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा जनभ्रेतस्थ राष्ट्रदा राष्ट्रमुखमयि दत्त विश्वभ्रेतस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा विश्वभ्रेतस्थ राष्ट्रदा राष्ट्रमुखमयि दत्तापाः स्वराजस्थ राष्ट्रदा राष्ट्रमुखमयि दत्त मधुमतीर्मधुमतीभिः मधुमतीर्मधुमतीभिः प्रत्यन्तं मोहि क्षत्रं क्षत्रिया यवन्वाना अनाधृष्टाः सीदतसहौजसो मोहि क्षत्रं क्षत्रिया यदधतीः सोमस्य द्विघिरसि तवेव मे द्विघिर्भूयात् अग्नये स्वाहा सोमा स्वाहा सवित्रे स्वाहा सरस्वत्यै स्वाहा पूषणे स्वाहा बृहस्पतये स्वाहेन्द्राय स्वाहा गोखाय स्वाहा श्लोकाय स्वाहा कुशाय स्वाहा भगाय स्वाहा चम्णे स्वाहा पवित्रे स्थो वैष्णव्यौ सवितर्पाः प्रसव उत्पूनाम्यच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः अनिवृष्टमसि वाचो बन्धुस्तपोजाः सोमस्य दात्रमसि स्वाहा राजस्वाहा सधमादोद्युम्निनीराप एता अनाधृष्टा अपस्योपसानाः। पस्त्यासु चक्रे वरुणाः सधस्थमपाग्गुशिशुर्मातृतमास्वन्ताः क्षत्रस्योल्बमसि क्षत्रस्य जराज्वसि क्षत्रस्य जो नीरसि क्षत्रस्य नाभिरसीन्द्रस्य पात्रेक्ष्णोमसि मित्रस्य वरुणस्यासि त्वयायं वृत्रं वधेत द्रेवासि रुजासि क्षुमासि पातैनं प्राञ्चं पातैनं प्रत्यञ्चं पातैनं तिर्यञ्चं दिग्भ्यः पात आविर्मर्जा आवित्तो अग्निर्गृहपतिरा वित्त इन्द्रो वृद्धश्रवा आवृतौ मित्रावरुणौ धृतव्रता वा वित्ताः पूषा विश्ववेदा आवित्तेद्या वा पृथिवी पृथिवी विश्वशम्भुवा वा वित्तादितिरुरुशर्मा अवेष्टानन्दशूकाः प्राचीमारो गायत्री त्वा वसुरथन्तर्गो सामत्रिवृत्स्तोमो वसन्त रेतुर्ब्रह्मद्रवीणं दक्षिणामारो अदृष्टुप्पावतु बृहत्साम पञ्चदशस्तो मोग्रीक्ष्म ऋतुः क्षत्रं द्रवीणं प्रतीचीमारो जगति त्वावतु वैरूपगो सामैकविगुंशस्तोमः साम सप्तदशस्तोमो ग्रीक्ष्म ऋतुः क्षत्रं वरेखा ऋतुर्विद्रवीणमुदीचीमारो हानुष्टुप्पावतु वैराजगु सामैकविगुंशस्तोमः शरदृतुः फलं द्रवीणमूर्ध्वामारो हपङ्क्तिस्त्वावतु शाक्वररैवते सामनितृणवत्रयस्त्रिगुंशौस्तो।